नमो नमः। शुभ अपराह्नम्। अधुना श्रीमद्भगवद्गीतायाः सप्तदशाध्यायस्य नवमश्लोकः व्याख्यायते। पूर्वमेव आलोचितं सात्विकानां पुरुषाणाम् आहारः कीदृशः भवन्ति, तेषां सात्विकानां जनानाम् आहाराः आयुवर्धकं बुद्धिवर्धकं बलवर्धकम् आरोग्यप्रदं स्वख्यदं प्रीतिदं रसयुक्तं भवन्ति। ते सात्विकाः सदैव भजनान्ते प्रसन्नाः भवन्ति, यतो हि तेषां भोजनम् अतीव हितकरं भवति, सुखकारकं रोगनिवारकं बलप्रदायकं भवति। सात्विकानां भोजनग्रहणेन मानसिकशान्तिः वर्धते, शरीरं सबलं स्वस्थम् उत्साहितं दृश्यते। यथा भोजनं तथा प्रतिक्रिया कथ्यते, उत्तमं चेत् भोजनं प्रतिक्रिया अपि उत्तमा भवेदिति। तदनन्तरं नवमश्लोकः ईदृशः अस्ति, कट्वाम्ललवणतीक्ष्णं तीक्ष्णरुक्षविदाहिनः आहाराराजसश्रेष्ठा दुःखशोकामयप्रदाः। राजसानाम् आहाराः दुःखप्रदाः, शोकवर्धकाः, आमयप्रदाः, रोगप्रदाः इति अर्थः। यतोहि तेषां भजनं कटु भवति, कटु अम्लयुक्तं भवति, लवणयुक्तं भवति, अत्युष्णं भवति, अत्युष्णम् अत्युष्णं भवति, तीक्ष्णं भवति, रुक्ष शुष्कं भवति, दाहकारकं विदाहिनः भोजनं विशेषरूपेण दाहकारकं भवति। एतेषां भोजनेन दुःखं वर्धते, चिन्ता वर्धते, रोगाणाम् उत्पन्नं भवति। अतः ईदृशः भोजनाः राजसः, ईदृशानि भोजनानि राजसानि कथ्यन्ते, ईदृशाः आहाराः राजसः कथ्यते, येन दुःखं प्राप्यते, शोकः वर्धते, रोगः समुत्पद्यते। पुनश्च तमसानां भजनविषये कथितमस्ति, यातयामं गतरसं पुतिपर्युषितं च यत् उच्छिष्टमपि च मेध्यं भोजनं तमसप्रियम्। ये जनाः आर्धं पक्वं भोजनं खादन्ति, यातयामं गतरसं रसरहितं भोजनं खादन्ति, शुष्कं निरसं, पर्यूषितं दुर्गन्धयुक्तं, पूति दुर्गन्धयुक्तं भोजनं खादन्ति, पर्यूषितम् अर्थात् पूर्वमेव पक्वं
पूर्वमेव पक्वं भोजनं खादन्ति, ये उच्छिष्टमपि खादन्ति, एतानि सर्वाणि भोजनानि अपवित्राणि कथ्यन्ते। एतानि अपवित्राणि भोजनानि तामसानां प्रियरूपाणि भवन्ति। एतानि भोजनानि तमसानां जनानां तमसानां जनानां इति कथ्यन्ते। एतेषां भोजनानां भोजनेन भक्षणेन रोगः वर्धते, दुःखं वर्धते। इति भावः। नमो नमः।